संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठ में हम विभक्ति श्रृंखला में पंचमी विभक्ति के बारे में जानकारी प्राप्त कर रहे थे। इस पाठ में आगे चलकर षष्ठी विभक्ति के बारे में जानकारी प्राप्त करेंगे। नमस्कारः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां हार्दं स्वागतम्। वयं पूर्वतन पाठे पंचमी विभक्ति विषये सम्यक् ज्ञातवन्तः। इदानीं किञ्चित् पुनस्मरणं कुर्मः। यथा वातायनात् बहिः मशकाः सन्ति, गृहात् बहिः अन्धकारः अस्ति। एतादृशवाक्यानि वदन्ति वा? वदतु। देवालयात् बहिः भिक्षुकाः उपविशन्ति। उपविशन्ति। पुनः वदतु। देवालयात् बहिः भिक्षुकाः उपविशन्ति। उत्तमम्। अहं प्रकोष्ठात् बहिः न गच्छामि। प्रकोष्ठात् बहिः। अहं प्रकोष्ठात् बहिः न गच्छामि। मुखात् बहिः जिह्वा न प्रसारयामि। जिह्वां न प्रसारयामि। पुनः वदतु। मुखात् बहिः जिह्वां न प्रसारयामि। उत्तमम्। अहं गृहात् बहिः शयनं करोमि। क्रीडाङ्गणात् बहिः न गच्छामि। देवालयात् बहिः जनाः पादरक्षाः स्थापयति। जनाः पादरक्षाः स्थापयन्ति। पुनः वदतु। देवालयात् बहिः जनाः पादरक्षाः स्थापयन्ति। उत्तमम्। अहं नगरात् बहिः गच्छामि। उत्तमम्। देवालयात् बहिः विशालमार्गाः सन्ति। नगरात् बहिः पर्वतः अस्ति। पुनः वदतु। नगरात् बहिः पर्वतः अस्ति। उत्तमम्। गृहात् बहिः उद्यानम् अस्ति। चित्रमन्दिरात् बहिः जनाः न सन्ति। उत्तमम्। प्रकोष्ठात् बहिः गमनं निषिद्धम्। अहं गुरुकुलात् बहिः न गच्छामि। अहं भारतात् बहिः न गच्छामि। उत्तमम्। अहं कर्णाटकात् बहिः न गतवान्। उत्तमम्। देवालयात् बहिः न क्रीडन्ति। वाटिकात् बहिः मार्गम् अस्ति। वाटिकायाः बहिः। वाटिकायाः बहिः मार्गः अस्ति। उत्तमम्। आरभ्य इत्यस्य प्रयोगे अपि पंचमी विभक्तिः भवति इति भवन्तः ज्ञातवन्तः। यथा ग्रामे सोमवासरात् आरभ्य ग्रामोत्सवः भवति। बुधवासरात् आरभ्य अस्माकं नगरे नाटकोत्सवः भवति। एवं आरभ्य इत्यस्य प्रयोगे पंचमी विभक्तिः भवति। एतादृशवाक्यानि वयम् इदानीं वदामः। वदतु। सोमवासरात् आरभ्य परीक्षा अस्ति। उत्तमम्। बुधवासरात् आरभ्य स्पर्धाः भवन्ति। 20 दिनाङ्कात् आरभ्य देवालये उत्सवः अस्ति। उत्तमम्। स्थिरवासरात् आरभ्य शालायां विरामः अस्ति। स्थिरवासरः इत्युक्ते शनिवासरः। पुनः वदतु। शनिवासरात् आरभ्य शालायां विरामः अस्ति। गुरुवासरात् आरभ्य क्रीडोत्सवः अस्ति। पंचमदिनाङ्के आरभ्य पंचमदिनाङ्कात् आरभ्य ग्रामे नाटकोत्सवः अस्ति। नाटकोत्सवः अस्ति। पूर्णवाक्यं वदतु। पंचमदिनाङ्कात् आरभ्य ग्रामे नाटकोत्सवः अस्ति। उत्तमम्। शुक्रवासरात् आरभ्य चलचित्रस्य परिवर्तनं भवति। कार्तिकमासात् आरभ्य अतीव उत्सवाः सन्ति। पुनः वदतु। कार्तिकमासात् आरभ्य अतीव उत्सवाः सन्ति।
सोमवासरात् आरभ्य दसरा महोत्सवः भविष्यति। शुक्रवासरात् आरभ्य देशाटनं करोमि। दशम दिनांकात् आरभ्य योगासनं करोमि। उत्तमम्। सोमवासरात् आरभ्य धारावाहिकं पश्यामि। भानुवासरात् आरभ्य पाठं पठिष्यामि। अहं प्रथमपृष्ठात् आरभ्य अन्तःपर्यन्तं चैत्रमासात् आरभ्य वसंत ऋतुः। पंचमी विभक्तेः विषये सम्यक् ज्ञातवन्तः। इतः परं का विभक्तिः? उत्तमम्। रामस्य पत्नी सीता, गणेशस्य पिता शिवः, लक्ष्म्याः पतिः नारायणः, मम लेखन्याः नाम हिरो। एतादृशानि वाक्यानि भवन्तः जानन्ति एव। तादृशवाक्यानि वदन्ति वा? मम मित्रस्य नाम वायुराजः। कृष्णस्य जन्मस्थानं मथुरा। पुनः वदतु। कृष्णस्य जन्मस्थानं मथुरा। मम सहोदरस्य नाम प्रदीपः। उत्तमम्। मम पुरस्य नाम रायदुर्गम्। उत्तमम्। मम माता देवता। पुनः वदतु। मम माता देवता। मम विद्यापीठस्य नाम पूर्णप्रज्ञ विद्यापीठम्। मम नगरस्य नाम जमालपुरम्। मम मातुलस्य नाम लक्ष्मीकान्तः। ऋतुसंहारस्य लेखकः कालिदासः। अमरकोशस्य लेखकः अमरसिंहः। मम भ्रातुः नाम राजेन्द्रः। उत्तमम्। मम नाम प्रमोदः। उत्तमम्। मम नाम पूर्णवाक्यं वदतु। मम नाम प्रमोदः। मम गृहस्य नाम श्रीनिकेतनम्। मम भ्रातुः नाम प्रसादः। अकारान्त आकारान्त शब्दानां षष्ठी विभक्ति रूपाणि कथं भवन्ति इति भवन्तः जानन्ति। एवमेव इकारान्त उकारान्त शब्दानां षष्ठी विभक्ति रूपाणि कथं भवन्ति इति इदानीं पश्यामः। हरिः कपिः इकारान्त शब्दौ। विष्णुः भानुः एतौ द्वौ उकारान्त शब्दौ। एतेषां षष्ठी विभक्ति रूपाणि कथं भवन्ति? हरिः हरेः, हरिः हरेः, कपिः कपेः, विष्णुः विष्णोः, भानुः भानोः। एवं हरिः हरेः, कपिः कपेः, विष्णुः विष्णोः, भानुः भानोः। एवं षष्ठी विभक्ति रूपाणि। एतस्य वाक्यानि कथं भवन्ति? हरेः भक्तः अर्जुनः, कपेः लाङ्गूलं दीर्घम् अस्ति, विष्णोः भक्तः प्रह्लादः प्रसिद्धः, भानोः प्रकाशः अधिकः अस्ति। एवं रूपाणि भवन्ति। कपेः चेष्टा आकर्षिका। पुनः वदतु। कपेः चेष्टा आकर्षिका। कवेः गीतं मधुरम्। आदिकवेः नाम वाल्मीकिः। उत्तमम्। अहं गुरोः आज्ञाम् अनुसरामि। ऋषये वन्दनं करोमि। ऋषये वन्दनं करोमि। क्रीडालोः शरीरं दृढम् अस्ति। उत्तमम्। बन्धोः गृहं समीपे अस्ति। मणेः हारः सुन्दरः। अहं विष्णोः देवालयं गमिष्यामि। पशुपालनं करणीयम्। पुनः वदतु।
पशोः पालनं करणीयम् पशोः पालनं करणीयम् अहं शिशोः लालनं करणीयम् करोमि अहं शिशोः लालनं करोमि अहं सेतोः बन्धनं करोमि कवेः कर्म काव्यम् अहं गुरोः सेवां करोमि उत्तमम् गिरेः मार्गः दुर्गमः उत्तमम् अहं गुरोः गृहं गच्छामि उत्तमम् सैनिकाः प्रभोः आज्ञां पालयन्ति बहु उत्तमम् एवमेव ऋकारान्त शब्दानां षष्ठी विभक्ति रूपाणि कथं भवन्ति इति इदानीं पश्यामः पिता पितुः माता मातुः कार्यकर्तुः पिता पितुः माता मातुः कार्यकर्ता कार्यकर्तुः एवं ऋकारान्त शब्दानां षष्ठी विभक्ति रूपाणि भवन्ति एतेषां वाक्यानि कथं भवन्ति इत्यपि पश्यामः अहं पितुः कार्यम् अनुसरामि अहं मातुः हस्तात् भोजनं कर्तुम् इच्छामि कार्यकर्तुः अद्य बहु कार्याणि सन्ति एतादृशानि वाक्यानि वयमपि वक्तुं शक्नुयामः अभ्यासं कुर्मः वा मातुः गानं शृणोमि अहं पितुः लेखनीं स्वीकरोमि अहं पितुः वस्त्रं नयामि अहं मातुः सेवां करोमि पुत्रः पितुः वाक्यं शृणोमि वाक्यं शृणोति पुत्रः पितुः वाक्यं शृणोति कार्यकर्तुः कार्यम् उत्तमम् अस्ति कार्यकर्तुः प्रयासः श्लाघनीयः भ्रातुः धनं स्वीकरोमि मम पितुः नाम मध्वाचार्यः पुनः वदतु मम पितुः नाम मध्वाचार्यः मातुः वात्सल्यं पश्यतु अहं कार्यकर्तुः गृहं गच्छामि अहं मम मातुः गृहं श्वः वा परश्वः गमिष्यामि अकारांत आकारांत इकारांत शब्दों का षष्ठी विभक्ति एक वचन रूप आप जानते ही हैं। इकारांत और उकारांत शब्दों के पंचमी विभक्ति में जो रूप होता है वही षष्ठी विभक्ति में भी होता है। जैसे हरे है, गिरे है, भानो, विष्णु हो। ऋकारांत शब्दों में भी यही क्रम है। वयम् इदानीं षष्ठी विभक्तेः विविधानि वाक्यानि एकवचने उक्तवन्तः उत्तमम् एवमेव बहुवचने कथं रूपाणि भवन्ति कथं वाक्यानि भवन्ति इत्यस्य अभ्यासं कुर्मः मार्गे पर्णानि पतन्ति वृक्षाणां पर्णानि मार्गे पतन्ति अत्र पुस्तकानि सन्ति पुस्तकानां यजमानः अहम् अत्र वस्त्राणि सन्ति वस्त्राणां वर्णः सुन्दरः बालकाः शालां गच्छन्ति बालकाः बालकानां शालां न गच्छन्ति एवं बालकाः बालकानां पुस्तकानि पुस्तकानां वृक्षाः वृक्षाणाम् एवं रूपाणि भवन्ति इदानीम् एतस्य विशेष अभ्यासं कुर्मः बालकस्य इति एकवचनं बहुवचने बालकानां बालकस्य
ಬಾಲಕಾನಾಂ ವದಂತು ಬಾಲಕಸ್ಯ ಕಿಂ ಭವತಿ ಪುಸ್ತಕಸ್ಯ ಗೃಹಸ್ಯ ವಿದ್ಯಾಲಯಸ್ಯ ನಾಯಕಸ್ಯ ಗಾಯಕಸ್ಯ ಸಜ್ಜನಸ್ಯ ಪಂಡಿತಸ್ಯ ಯಾತ್ರಿಕಸ್ಯ बहु उत्तमम् एवं बालकस्य बालकानाम् इत्यादि रूपाणि भवन्ति एवमेव आकारान्त शब्दाः सन्ति सञ्चिका एकवचने जानन्ति सञ्चिकायाः बहुवचने सञ्चिकानाम् सञ्चिकायाः सञ्चिकानां वदन्तु सञ्चिकायाः पुनः वदन्तु सञ्चिकायाः उत्तमम् एवमेव बालिकायाः पत्रिकायाः शिक्षिकायाः एवमेव ईकारान्त शब्दानां षष्ठी विभक्तौ बहुवचने रूपाणि कथं भवन्ति इति पश्यामः नदी ईकारान्त शब्दः अस्ति नद्याः इति षष्ठी विभक्ति एकवचनं बहुवचने नदीनां नद्याः नदीनां वदन्तु नद्याः एवमेव लेखन्याः भगिन्याः दर्व्याः दर्वीणाम् उत्तमम् एवमेव ईकारान्त शब्दानां नदीनां दर्वीणां नदीनां दर्वीणां तथैव लेखनीनाम् अंकनीनां द्रोणीनाम् एवं रूपाणि भवन्ति एवं बहुवचन रूपाणि वयं ज्ञातवन्तः। षष्ठी विभक्ति का बहुवचन रूप अतीव सरल है, जैसे जनानां, नगराणां, हरीणां, पशूनां। वयमिदानीम् एकं सुभाषितं शृणुमः। श्रियः प्रदुग्धे विपदोरुणद्धि यशांसि सूते मलिनं प्रमार्ष्टि संस्कारशौचेन परं पुनीते संस्कारशौचेन परं पुनीते शुद्धा हि बुद्धिः किल कामधेनुः शुद्धा हि बुद्धिः किल कामधेनुः श्रियः प्रदुग्धे विपदो रुणद्धि यशांसि सूते मलिनं प्रमार्ष्टि संस्कारशौचेन परं पुनीते संस्कारशौचेन परं पुनीते शुद्धा हि बुद्धिः किल कामधेनुः शुद्धा हि बुद्धिः किल कामधेनुः। श्रुतस्य सुभाषितस्य अर्थः एवमस्ति बुद्धिः संपदं ददाति अर्थात् बुद्धिबलादेव विद्यां संपाद्य उद्योगं कृत्वा धनादिकं संपादयन्ति। सूक्ष्मबुद्ध्या विचिन्त्य अपायात् रक्षिताः भवन्ति जनाः। एवमेव अत्यन्तं तपः कृत्वा सूक्ष्मबुद्ध्या ध्यात्वा मलिनानि प्रमार्ष्ट्य शुद्धबुद्धिं प्राप्य पवित्राः भवन्ति जनाः। एवं यशस्वितया कार्याणि साधयन्ति बुद्धिमन्तः एव जनाः। अतः शुद्धा बुद्धिः कामधेनुः इव। अतः एव चाणक्यः वदति स्म बुद्धिस्तु मागान् मम
सर्वाणि गच्छन्तु नाम मम बुद्धिः एका सदा तिष्ठतु इति सः वदति स्म। तथैव अस्मत् प्राचीनाः धियो यो नः प्रचोदयात् इति सदा सद्बुद्धिं प्रार्थयन्ते स्म। वयमपि सदा सद्बुद्धिं प्रार्थयामहे। एकाग्रबुद्ध्या चिन्तयित्वा ध्यात्वा मलिनानि प्रमार्ज्य उत्तमान् संस्कारान् प्राप्य जनाः पवित्राः भवन्ति। सुभाषित का अर्थ। शुद्ध बुद्धि कामधेनु के समान होती है। बुद्धि धन प्रदान करती है, विपत्तियों का नाश करती है, यश तथा कीर्ति को बढ़ाती है, मलिनता का नाश करती है तथा उत्तम संस्कारों द्वारा हमें पवित्र करती है। अहम इदानीम एकां कथां वदामि। कस्मिंश्चित् आश्रमे कश्चन गुरुः वसति स्म। तस्य एकः शिष्यः आसीत्। शिष्यं गुरुः प्रीत्या पाठयति स्म। पाठमध्ये गुरुः तदा तदा वदति स्म, शिष्या मांसभक्षणं न करणीयं, प्राणिहत्या न करणीया इति बोधयति स्म। शिष्यः तत् तदा तदा श्रुत्वा प्रक्षुब्धः भवति स्म। सः एकदा चिन्तितवान्, मम गुरुः सर्वदा प्राणिहत्या न करणीया, मांसभक्षणं न करणीयम् इति वदति, सः किं करोति इति सः कुतूहलेन एकस्मिन् दिने गुरोः गृहं निश्शब्दं गतवान्। वातायनतः दृष्टवान्, तत्र गुरुः भोजनार्थम् उपविष्टवान् आसीत्। पर्णं पुरतः सज्जम् आसीत्। पर्णे मांसखण्डाः आसन्। गुरुः एकैकं मांसखण्डमेव खादति स्म। एतस्य कोपः आगतः। अरे, मम गुरुः उपदेशं करोति प्राणिहत्या न करणीया, मांसभक्षणं न करणीयम् इति, परन्तु एतस्य आचरणम् अन्यदेव अस्ति। यद् उपदिशति तत् सः न आचरति। एषः कीदृशः गुरुः इति विचिन्त्य कोपेन अन्तः प्रविष्टवान्। गुरोः पुरतः स्थितवान् च। शिष्यः उक्तवान्, गुरो, किमिदम् अकार्यं? भवान् तु वदति मांसभक्षणं न करणीयमिति, परन्तु भवानेव खादन् अस्ति इति। तदा गुरुः मौनेनैव स्वकार्यम् अनुसृतवान्, किमपि न उक्तवान्। शिष्यः निरीक्ष्यमाणः तत्रैव स्थितवान्। गुरोः भोजनं समाप्तं। सः हस्तौ प्रक्षालितवान्। अनन्तरं दीपेन सह बहिः आगतवान्। शिष्यः अपि गुरोः अनुसरणं कृतवान्। गुरुः शिष्यं पृष्टवान्, भोः शिष्य, अत्र कोऽपि मृगः दृश्यते वा इति। शिष्यः उक्तवान्, न कोऽपि मृगः दृश्यते इति। तदा झटिति गुरुः ध्यानं कृतवान्। तदा एव तस्य पुरतः एकः मृगः आविर्भूय वनं प्रति धावितवान्। शिष्यः विस्मितः जातः। गुरुः शिष्यं पृच्छति, भोः, आवयोः मध्ये कः ज्ञानी इति भवान् चिन्तयति इति। तदा शिष्यः चिन्तयति, यद्यपि मम गुरुः अन्यम् उपदिशति परन्तु न आचरति, परन्तु अहं तु मूर्ख एव। एवं विचिन्त्य गुरुं वदति, भोः, भवान् ज्ञानी इत्यत्र प्रमाणं किम्? अहं तु मूर्ख एव, भवान् ज्ञानी इत्यत्र प्रमाणं किम् इति पृच्छति। तदा गुरुः वदति, भोः, एषः प्राणी इदानीं वनं प्रति धावितवान्। सः वने सम्यक् आहारादिकं स्वीकृत्य पुष्टः भूत्वा पुनः मम समीपे आगच्छति मम मन्त्रबलात्। अहं मन्त्रबलादेव तं प्राणिनं मारयित्वा भागद्वयं करोमि। एकं भागं मध्याह्ने स्वीकरोमि, पुनः सायंकाले द्वितीयार्धभागं स्वीकरोमि। पुनः भोजनोत्तरम् एवं प्राणिनं सञ्जीव्य वनं प्रति प्रेषयामि। एवं यः प्राणिनं मारयित्वा खादित्वा पुनः जीवयितुं समर्थः भवति, सः अत्यन्तं समर्थः। सः केवलं प्राणिनं मारयितुं शक्नोति, मांसखण्डमपि भक्षयितुं शक्नोति। एवं भक्षणयोग्यं प्राणिनं मारयित्वा पुनः सञ्जीवयितुं यः शक्नोति, सः केवलं प्राणिहत्यां कर्तुं शक्नोति, न तु अन्यः। शिष्यः एतद् दृश्यं दृष्ट्वा विस्मितः जातः। निश्चयेन मम गुरुः ज्ञानी इति। सः
गुरोः प्रणामं कृत्वा क्षमां प्रार्थितवान्। कथायाः अर्थं ज्ञातवन्तः किल? धन्यवादः। नमो नमः। इसी के साथ अब यह पाठ समाप्त होता है। अगले पाठ में फिर मिलेंगे, तब तक के लिए धन्यवाद। Thank you.